Recording. चतुर्थस्कन्धः अथ चतुर्थोऽध्यायः, fourth chapter from श्लोका 11. श्रीदेवी उवाच न यस्य लोकेऽस्यतिशायनः प्रियः तथा प्रियो देहभृतां प्रियात्मनः तस्मिन् समस्तात्मनि मुक्तवैरके ते भवन्तं कथमः प्रतीपयेत् दोषान् परेषां हि गुणेषु साधवः गृह्णन्ति केचिन्न भवादृशा द्विज गुणांश्च फल्गून् बहुलीकरिष्णवयो महत्तमास्तेषु अविदद्भवानघम् आश्चर्यमेतद्यदसत्सु सर्वदा महद्विनिन्दा पुनपात्मवादिषु तेर्ष्यं महापुरुषपादपांसुभिः निरस्ततेजःसतु तेव शोभनम् यद्वयक्षरं नाम गिरेरितं नृणाम् सकृत्प्रसङ्गात् अघमाशु हन्ति तत् पवित्रकीर्तिं तमलङ्घ्य शासनम् भवानहो द्वेष्टि शिवं शिवेतरः Amen.
पद्मं महता मनोलिभिः निषेवितं ब्रह्मरसासवार्चिभिः लोकस्य यद्वर्षति चाचिषोत्तिनः तस्मै भवान् दृश्यति विश्वबन्धवे किं वा शिवाख्यमशिवं न विदुष्पदन्ये ब्रह्मादयस्तमवकीर्य जटाश्मशाने तन्माल्यभस्म नृकपाल्यवसत्पिशाचैः मूर्धबिल्ददति तच्छरणावशिष्टम् कर्णोऽपि दाय गिरियाद्यदकल्प ईशे धर्मावितर्यस्य निबृन्दिभिरस्यमाने प्रसख्य रुषतीम् असतीं प्रबुश्चे जिह्वाम् असूनपि ततो विसृजेत् स धर्मः अतस्तवोत्पन्नमिदं कलेवरम् न धारयिष्ये शितिकण्ठगर्हिणः श्रद्धस्य मोहादिविशुद्धिमन्दसो विगुप्सितस्योद्धरणं प्रचक्षते न वेदवादाननुवर्तते मतिः स्वल्वेव लोके रमतो महामुनेः
पृथक् स्वयेव धर्मेण कर्म प्रवृत्तं च निवृत्तमप्लुतम् कर्म प्रवृत्तं च निवृत्तमप्लुतम् वेदे विविच्यो भयलिङ्गमाश्रितम् निरोधितद्यौगपदैककर्तरि वयं तथा ब्रह्मणि कर्म नच्छति पावः पदव्यः पितरत्पदास्थिता या यज्ञशालासु न धूमवर्त्मभिः கண்ணா மாத்தி மாத்தி கூப்பிடுறா கண்ணா கொஞ்சம் அம்மாவை கூப்பிடு போல என்னாச்சு தெரியலையேம்மா மாத்தி மாத்தி கூப்பிடுறா அம்மா அக்ஷயா எல்லாம் திருப்பி போடுங்க